श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः। गीतायाः प्रारम्भकाले संजयं प्रति धृतराष्ट्रस्य आसीत् प्रश्नः। संजय धर्मक्षेत्रे कुरुक्षेत्रे युद्धेच्छवः समुपस्थिताः पाण्डुपुत्राः तथा मामकाः दुर्योधनादयः किं कृतवन्तः? इदानीं यावन् न सूचितं यत् तत् क्षेत्रं क्व स्थितं विद्यते, किन्तु येन महापुरुषेण यस्मिन् क्षेत्रे युद्धं वर्णितं स्वयमेव प्रस्तुताध्याये तस्य क्षेत्रस्य असौ निर्णयं ददाति। यदिदं क्षेत्रं वस्तुतः विद्यते क्व? श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। कौन्तेय, इदं शरीरमेव क्षेत्रमस्ति। इदं रहस्यं यः सम्यक् प्रकारेण जानाति स क्षेत्रज्ञः समुच्यते। स क्षेत्रज्ञः तस्मिन् नास्ति निबद्धः, प्रत्युत तस्य मात्र सञ्चालकः अस्ति। एवं तत्तत्त्वस्य अनुशीलनकर्तृभिः महापुरुषैः प्रत्यपादि। शरीरन्तु एकमेव। अस्मिन् धर्मक्षेत्रकुरुक्षेत्रे द्वे क्षेत्रे कथं सम्भवे? वस्तुतः अस्मिन् एकस्मिन् एव शरीरस्य अन्तराले अन्तःकरणस्य द्वे प्रवृत्ति पुरातन्यौ स्तः। एका तु परमधर्मे परमात्मनि प्रवेशदायिका पुण्यमयी प्रवृत्तिः दैवी सम्पदस्ति। अपरा च आसुरी सम्पत् दूषितदृष्टिकोणेन यस्याः गठनं भवति, या नश्वरे संसारे विश्वासं दापयति। यदा आसुरी सम्पदः बाहुल्यं भवति तदा इदं शरीरं कुरुक्षेत्रायते। अस्य शरीरस्य च अन्तराले यदा दैवी सम्पदः भवति बाहुल्यं तदेदं शरीरं धर्मक्षेत्रं समुच्यते। अयम् उत्थानपतनं निरन्तरं विद्यमानं विद्यते, किन्तु तत्त्वदर्शिनः महापुरुषस्य सान्निध्येन यदा कश्चित् अनन्यभक्तिद्वारा आराधनायां प्रवर्तते तदा द्वयोः प्रवृत्तयोः मध्ये निर्णायकयुद्धस्य सूत्रपातः सञ्जायते। क्रमशः दैवी सम्पदुत्थानम् आसुरी सम्पदः शमनं सम्भवति। आसुरी सम्पदः सर्वथा शमने जाते सति तदुत्तरं परमदेवस्य दिग्दर्शनस्य अवस्था समायाति। दर्शनेन सहैव दैवी सम्पदः आवश्यकता समाप्ता भवति। अतः सापि दैवी सम्पत् परमात्मनि स्वतः विलीयते। भजनस्य कर्ता पुरुषः परमात्मनि प्रवेशं लभते। 11 अध्याये अर्जुनः अपश्यत् कौरवपक्षानन्तरं पाण्डवपक्षीयाः अपि योद्धारः योगेश्वरे विलीनाः भवन्ति। अस्य विलयानन्तरं पुरुषस्य यत् स्वरूपं तदेव क्षेत्रज्ञः ज्ञेयः। अग्रे पश्यन्तु। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत।
क्षेत्रक्षेत्रज्ञयोर्ज्ञानम् यत्तज्ज्ञानं मतं मम। अर्जुन, त्वं सर्वेषु क्षेत्रेषु माम् एव क्षेत्रज्ञं विद्धि। अर्थात् अहमेव क्षेत्रज्ञोऽस्मि। य इदं क्षेत्रं जानाति स क्षेत्रज्ञः अस्ति। इत्थं तस्य साक्षात् ज्ञातारः महापुरुषाः वर्णयन्ति। श्रीकृष्णश्चापि कथयति, अहमपि क्षेत्रज्ञोऽस्मि। अर्थात् श्रीकृष्णः अपि एकः योगेश्वरः एव आसीत्। क्षेत्रक्षेत्रज्ञयोः अर्थात् विकारसहितप्रकृतिपुरुषयोः तत्त्वतः अवबोधनं ज्ञानमस्ति। एवं मे सम्मतिः अर्थात् साक्षात्कारसहितस्य अस्य बोधस्य नाम ज्ञानमस्ति। वृथा वादविवादस्य नाम ज्ञानं नास्ति। तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। तत्क्षेत्रं यादृशमस्ति तथा च यत् विकारयुक्तमस्ति तथा यस्मात् कारणात् सम्भूतं तथा तत्क्षेत्रज्ञः अपि योऽस्ति यादृशश्च प्रभावसम्पन्नोऽस्ति तत्सर्वं मत्तः संक्षेपतः शृणु। अर्थात् क्षेत्रं विकारयुक्तमस्ति। कस्माच्चित् कारणात् विकारयुक्तम् अभवत् यदा तु क्षेत्रज्ञः प्रभाववद् अस्ति। अहमेव कथयामि, नैतत् तथ्यमस्ति। ऋषयः अपि कथयन्ति। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। एतत् क्षेत्रक्षेत्रज्ञयोः अस्तित्वं ऋषिभिः विविधप्रकारेण गीतमस्ति। तथा नानाप्रकारेण वेदानां सम्मत्या विभाजितं कृत्वापि वर्णितं विद्यते। तथा विशेषरूपेण कृतनिश्चयैः ब्रह्मसूत्रस्य वाक्यैरपि तदेव कथितमस्ति। अर्थात् वेदान्तः, महर्षिः, ब्रह्मसूत्रम्, अहञ्च एकमेव तथ्यं वर्णयामि। श्रीकृष्णः तदेव कथयति यत् सर्वैः उपयुक्तैः कथितम्। किं तावत् शरीरं नाम क्षेत्रं यदेवास्ति यावत् दृश्यते। अत उपरि कथयति कृष्णः, महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। अर्जुन, पञ्चमहाभूताः अर्थात् क्षितिः, जलं, पावकः, गगनं, समीरः, तथा च अहङ्कारः, बुद्धिः, चित्तञ्च। अत्र चित्तस्य नाम न गृहीत्वा तदव्यक्तपराप्रकृतिः कथिता। अर्थात् मूलप्रकृतेः उपरि प्रकाशः प्रसारितः, यस्यां पराप्रकृतिः अपि सम्मिलिता अस्ति। ततः उपर्युक्ताष्टधा मूलप्रकृतयः सन्ति। तथा दशेन्द्रियाणि अक्षिः, श्रोत्रं, घ्राणः, त्वक्, जिह्वा, हस्तौ, पादौ, उदरम्, उपस्थः, गुदा, चैकं मनः, पञ्चज्ञानेन्द्रियाणां च विषयाः रूपं, रसः, गन्धः,
शब्दः स्पर्शः च सन्ति तथा इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सर्वस्य च समूहं स्थूलदेहस्य इदं पिण्डं चेतना धैर्यं च इत्थं विकारसहितमिदं क्षेत्रं संक्षेपतः वर्णितम्। संक्षेपतः इदमेव क्षेत्रस्य स्वरूपमस्ति, यस्मिन् क्षेत्रे सदसदुक्तं बीजं संस्काररूपेण अंकुरति। शरीरमेव क्षेत्रमस्ति। शरीरान्तर्गतम् उपादानभूतं किमस्ति वस्तु? तदा तु पूर्वोक्तानि पञ्चतत्त्वानि दशेन्द्रियाण्येकं मनः चेत्यादयः यथा लक्षणमुपरि सङ्कलितम्। एतेषां सामूहिकः सङ्घातः पिण्डः शरीरमस्ति। यावद् इमे विकाराः स्थास्यन्ति तावद् इमं पिण्ड शरीरमपि वर्तिष्यते। एतस्मात् यद् इदं विकारैः निर्मितम् अस्ति साम्प्रतं तस्य क्षेत्रस्य स्वरूपं द्रष्टव्यम्। यदस्मिन् क्षेत्रे लिप्तं न भवति प्रत्युतत्ततः निवृत्तम् अस्ति। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः। अर्जुन, मानापानयोः अभावः, दम्भाचरणस्य अभावः, अहिंसा अर्थात् अहिंसायाः अर्थः केवलम् एतावद् न भवति यत् पिपीलिकामपि मा जहि। श्रीकृष्णेन उक्तं स्वात्मानम् अधोगतौ मा प्रापय। आत्मनः अधोगतेः कारणं हिंसा अस्ति। आत्मनः उत्थानं शुद्धा अहिंसा कथ्यते। एतादृशः पुरुषः अन्यस्य आत्मानम् उत्थापयितुम् उन्मुखः भवति। अस्याः समारम्भः कस्मै जनाय अपि खेदस्य अप्रदानेन भवति। एषा अहिंसा। क्षमाभावः, मनसः वाण्याश्च सारल्यम्। आचार्योपासना अर्थात् श्रद्धाभक्तिभ्यां सहिता सद्गुरुसेवा उपासना च तस्य गुरोः। पवित्रता अंतःकरणस्य चाञ्चल्यान्मुक्तिः। मनसा सहितम् इन्द्रियमाध्यमेन शरीरनिग्रहश्च तथा च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। अस्य लोकस्य परलोकस्य च दृष्टश्रुतभोगेषु अनासक्तिः, अहन्तायाः अभावः, जन्ममरणयोः, वृद्धावस्थायाः, रोगभोगयोः, दुःखदोषस्य मुहुर्मुहुः चिन्तनम्। असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु। पुत्रे, स्त्रियां, धने, गृहादौ च आसक्तेः अभावः। प्रियाप्रिययोः प्राप्तौ चित्ते सदा समतायाः स्थितिः।
मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि। मयि नाम श्रीकृष्णः एकः आसीत् योगी, अर्थात् कृष्णवत् कस्मिन् महापुरुषे इति अनन्ययोगेन अर्थात् योगातिरिक्तं नान्यत् किमपि संस्मरणम् अव्यभिचारिणी भक्तिः नाम इष्टातिरिक्तं नान्यस्य चिन्तनम् एकान्तस्थानस्य सेवनं मनुष्यसमूहे निवासस्य आसक्तेः अभावः तथा अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा। आत्मनः आधिपत्यवति ज्ञाने एकरसा स्थितिः तत्त्वज्ञानस्य च अर्थस्वरूपम्। परमात्मनः साक्षात्कार एतत् सर्वं ज्ञानमस्ति। इतः विपरीतं सर्वम् अज्ञानं कथितमस्ति। तस्य च परमतत्त्वपरमात्मनः साक्षात्कारेण सह प्राप्तव्या बोधस्य नाम ज्ञानमस्ति। चतुर्थाध्याये तेनोक्तं यत् यज्ञस्य पूर्तौ यज्ञः यम् अवशेषं त्यजति तस्य ज्ञानामृतस्य पानकर्ता सनातने ब्रह्मणि प्रवेशं प्राप्नोति। अतः ब्रह्मणः साक्षात्कारेण सह प्राप्तम् अवबोधं ज्ञानम् अस्ति। अत्रापि तदेव कथ्यते यत् तत्त्वस्वरूपपरमात्मनः साक्षात्कारस्य नाम ज्ञानमस्ति। अतः विपरीतं सर्वम् अज्ञानम् अस्ति। अमानित्वादि पूर्वोक्तानि लक्षणानि अस्य ज्ञानस्य पूरकानि सन्ति। अयं प्रश्नः परिपूर्णः जातः। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। अर्जुन, यद् ज्ञेयमस्ति तथा यद् ज्ञात्वा मरणधर्मा मनुष्यः अमृततत्त्वं लभते तज्ज्ञानं सम्यग् रूपेण वदिष्यामि। स आदिरहितं परब्रह्म न सदसदपि च न कथ्यते। यतोहि यावत् तत् पृथगस्ति तावत् सदुच्यते। यदा च मनुष्यः तस्मिन् समाहितो जातः तदा कः कं ब्रूयात्? एक एवावशिष्यते, अपरस्य भानं निवर्तते। एवं स्थितौ तद्ब्रह्म न सत् न च असत्। प्रत्युत यः स्वयं सहजोऽस्ति तदेवास्ति। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। तद्ब्रह्म परितः पाणिपादवान् सर्वतो नेत्रशीर्षयुतः मुखपरितः तथा सर्वतः श्रोतवान् श्रोता च अस्ति। कुतो हि तद्ब्रह्म जगद्व्याप्तं कृत्वा स्थितमस्ति। सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम्
असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च। तद् ब्रह्म सर्वेषाम् इन्द्रियाणां विषयाणां ज्ञाता अस्ति, पुनरपि सर्वेभ्यः इन्द्रियेभ्यः रहितम् अस्ति। तद् ब्रह्म आसक्तिरहिते सत्यपि गुणैः अतीते सत्यपि सर्वं धारयति पोषयति सर्वान् गुणान् भुनक्ति च, अर्थात् एकमेकं कृत्वा सर्वान् गुणान् आत्मनि विलीनयति। यथा कृष्णेन कथितं यत् यज्ञानां तपसां च भोक्ताहमस्मि, अन्ते सर्वगुणाः मयि विलयाः भवन्ति। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत्। तद् ब्रह्म सर्वेषां जीवानां बहिः अन्तश्च परिपूर्णमस्ति, चररूपेण अचररूपेण च तदेवास्ति। सूक्ष्मतया तन्न दृष्टिपथायते अविज्ञेयमस्ति, मनसः इन्द्रियेभ्यः च परं वर्तते, तथा अतिसमीपे अतिदूरे च तदेवास्ति। अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च। अविभाज्यं च भूत्वा तत्सम्पूर्ण चराचर भूतेषु पृथक् पृथग्वत् प्रतीयते। स ज्ञातुमर्हः परमात्मा समस्तभूतान् उत्पादयति, भरति पोषयति, तथान्ते संहरति च। अत्र बाह्याभ्यन्तरयोः उभयोः भावयोः उपरि संकेतः कृतः विद्यते। यथा बहिः जन्माभ्यन्तरे जागृतिः, बहिः पालनम्, आभ्यन्तरे योगक्षेमयोः निर्वाहः, बाह्ये शरीरस्य परिवर्तनम्, आभ्यन्तरे सर्वस्य विलयः, अर्थात् जीवोत्पत्तेः कारणानां लयः। तेन लयेन सह आत्मस्वरूपं प्राप्तं करोति। एतत् सर्वं तस्य ब्रह्मणः लक्षणानि। ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। तज्ज्ञेयं ब्रह्म ज्योतिषामपि ज्योतिः तमसः अतिदूरं समुच्यते। तत्पूर्णज्ञानस्वरूपमस्ति। पूर्णज्ञाता ज्ञातुं योग्यं ज्ञानद्वारेणैव च प्राप्तुम् अर्हम् अस्ति। साक्षात्कारेण सह लब्धुमर्हस्य अवबोधस्य नाम ज्ञानमस्ति। एवं भूतावबोधेनैव तस्य ब्रह्मणः ज्ञानं सुसम्भवम्। तद्ब्रह्म सर्वेषां हृदये स्थितमस्ति। तस्य निवासस्थानं हृदयमस्ति। अन्यत्रान्वेषेण तन्न मिलति। अतः हृदये ध्यानेन तथा योगाचरणेन चैव तद्ब्रह्मणः प्राप्तेः विधानमस्ति। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तेषु
भक्त एतद्विज्ञाय मद्भावायोपपद्यते। अर्जुन, अलम एतदेव क्षेत्रं ज्ञानं तथा ज्ञेयस्य परमात्मनः स्वरूपं संक्षेपतः वर्णितम्। एतज्ज्ञात्वा मम भक्तः मम साक्षात् स्वरूपं प्राप्नोति। इदानीं यावत् श्रीकृष्णः यस्य नाम क्षेत्रम् उक्तवान् आसीत् तदेव प्रकृतिः। यं क्षेत्रज्ञं कथितवान् आसीत् तमिदानीं पुरुषशब्देन संकेतयति। प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। इमां प्रकृतिञ्च पुरुषञ्च उभयम् अनादिं विद्धि। इत्थं सर्वे विकाराः त्रिगुणमयी प्रकृतितः समुत्पन्नाः जाताः इति जानीहि। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। कार्यं करणञ्च नाम यस्य द्वारा कार्याणि क्रियन्ते विवेकवैराग्यादिः तथा अशुभकर्म सम्पादने कामक्रोधादयः करणानि सन्ति। तानि उत्पादयितुं हेतुः प्रकृतिरेव कथ्यते। तथा च अयं पुरुषः सुखदुःखानि भोक्तुं कारणं समुच्यते। प्रश्न उदेति, किं स भोगं भुञ्जान एव स्थास्यति उद्वा इतः कदाप्यवकाशोऽपि मेलिष्यति। यदा प्रकृतिः पुरुषश्चोभयम् अनादिस्तः तदा कोऽप्युभाभ्यां कथं मुक्तो भविष्यति। अत उपरि कथयति कृष्णः। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु। प्रकृतेः तन्मध्ये संस्थितः पुरुष एव प्रकृतितः उत्पन्नान् गुणानां कार्यरूपपदार्थान् भुनक्ति। एतेषां गुणानां च सङ्गः एव अस्य जीवात्मनः सदसद्योनिषु जन्मग्रहणस्य कारणमस्ति। अस्मिन् कारणे अर्थात् प्रकृतेः गुणानां सङ्गे समाप्ते सत्येव जन्ममृत्योः मुक्तिर्मिलति। साम्प्रतं तस्मिन् पुरुषे प्रकाशं वितनोति यत् सः पुरुषः केन प्रकारेण प्रकृतिस्थः वर्तते। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। स पुरुष उपद्रष्टा हृदयदेशे नितान्तसमीपस्थः पाणिपादं मनसि च भवतः यावान् समीपोऽस्ति ततोऽप्यधिकः समीपस्थः द्रष्टुः रूपे संस्थितोऽस्ति। तस्य प्रकाशे भवान् सत्करोतु असत्करोतु तेन तस्य नास्ति प्रयोजनम्। स साक्षीरूपेण विद्यमानः अस्ति। साधनायाः यथार्थक्रमस्य यदा ग्रहणे समायाते तदा
पथिकः किञ्चिदुपरि स्थितः भवति, परमात्मानम् अभिलक्ष्य अग्रेसरः अभवत्, तदा द्रष्टुः पुरुषस्य क्रमः परिवर्तितो भवति। सः अनुमन्ता नाम अनुमतिप्रदानं कर्तुं प्रारभते, अनुभवं दातुं लगति। साधनाद्वारेण समीपञ्च प्राप्ते सति स एव पुरुषः भर्ता भूत्वा भरणपोषणं कर्तुं यतते, यस्मिन् भवतः योगक्षेमस्य अपि व्यवस्थां निवर्तयति। साधनायां जातायां सूक्ष्मायां स एव भोक्ता भवति। भोक्तारं यज्ञतपसाम् अर्थात् यज्ञः तपः यत्किञ्चित् सम्भवति सर्वं स पुरुषः गृह्णाति। यदा ग्रहणं कृत्वा निवर्तते तस्य पश्चात् आगतायां स्थितौ महेश्वरः महदीश्वररूपे परिणतो भवति। स प्रकृतेः स्वामित्वम् आदधाति, किन्तु अद्यापि प्रकृतिः जीविता अस्ति, तस्मादेव तस्याः स्वामित्वं जीवति। अस्मादपि उन्नतावस्थायां स एव पुरुषः परमात्मेति चाप्युक्तः अर्थात् यदा परमेण संयुक्तः भवति तदा परमात्मा प्रोच्यते। अनेन प्रकारेण शरीरे विद्यमानः अपि अयं पुरुषः आत्मनः परः बोद्धव्यः। सर्वथा अयं पुरुषः प्रकृतिपरतो वर्तते। अन्तरम् एतावदस्ति यदयं प्रारम्भे द्रष्टारूपेणासीत्, क्रमशः शनैः शनैः जाते समुत्थाने परमस्य स्पर्शं कृत्वा परमात्मरूपेण परिणतो भवति। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। अनेन प्रकारेण पुरुषं सगुणां प्रकृतिं च यो मनुष्यः साक्षात्कारेण सह विदितं करोति, सः सर्वप्रकारेण निर्वाहयन्नपि पुनर्जन्म न प्राप्नोति। अर्थात् तस्य पुनर्जन्म न भवति, इयमेव मुक्तिः अस्ति। इदानीं यावत् योगेश्वरः श्रीकृष्णः ब्रह्मप्रकृत्योः प्रत्यक्षज्ञानेन सह प्राप्तव्यां परमगतिम् अर्थात् तस्य पुनर्जन्मनः निवृत्तेः उपरि प्रकाशं प्रासारयत्। साम्प्रतञ्चासौ तत् योगोपरि बलं ददाति, यस्य प्रक्रियास्ति आराधना। कुतो हि अस्य कर्मणः कार्यरूपम् अददानः कोऽपि न प्राप्नोति। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे। अर्जुन, तम् आत्मानम् अर्थात् परमात्मानं केचन मनुष्याः तु आत्मना नाम स्वान्तरचिन्तनस्य ध्यानस्य द्वारेण आत्मनि अर्थात् हृदयदेशे पश्यन्ति। केचन सांख्ययोगद्वारेण अर्थात् स्वशक्तिं बुद्ध्वा तस्मिन् कर्मणि प्रवर्तन्ते। अन्ये च बहवः तम् इष्टं निष्कामकर्मयोगेन पश्यन्ति। ससमर्पणं तस्मिन् नियतकर्मणि भवन्ति प्रवृत्ताः। प्रस्तुतश्लोके मुख्यसाधनमस्ति ध्यानम्।
तस्मिन् ध्याने प्रवर्तितुं सांख्ययोगस्य निष्कामकर्मयोगस्य च धारायुगलम् अस्ति। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। परन्तु अपरे ये साधनाज्ञानवञ्चिताः सन्ति ते उक्तप्रकारेण अजानानः अपि अन्येभ्यः अर्थात् अपरे ये तत्त्वज्ञाः महापुरुषाः सन्ति तेषां सान्निध्यात् श्रुत्वैव उपासते। ते श्रवणपरायणाः अपि पुरुषाः मृत्युरूपं संसारसागरं निस्सन्देहं तरन्ति। अतः कुत्रापि न मिलेत् सफलता तदा सत्सङ्गः करणीयः। यावत् संजायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। हे अर्जुन, यावन्मात्राणि स्थावरजङ्गमाख्यानि वस्तूनि उत्पद्यन्ते तानि सर्वाणि त्वं क्षेत्रक्षेत्रज्ञयोः सङ्गात् उत्पन्नानि इति बुध्यस्व। कदा भवति प्राप्तिः? अत उपरि कथयति कृष्णः। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। यः पुरुषः विशेषरूपेण विनाशं प्राप्नुवत्सु चराचर सर्वेषु जीवेषु नाशरहितं परमेश्वरं समभावेन संस्थितं पश्यति स एव यथार्थम् अवलोकयति। अर्थात् तस्याः प्रकृतेः विशेषरूपेण जाते विनष्टे सत्यपि स परमात्मस्वरूपः अस्ति। अतः पूर्वं नहि अस्मिन्नेव प्रकरणे पूर्वम् 8 स उक्तवान् आसीत् भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः। अर्थात् भूतानां ये सदसद्भावाः तैः कृता या संस्कार संरचना तस्याः निर्मूलनम् एव कर्मणः पराकाष्ठा कथ्यते। तदा तु कर्म परिपूर्णमस्ति। तदेवात्र विस्फोटयन् ब्रवीति यश्चराचरभूतान् विनश्यतः परमेश्वरञ्च समभावेन स्थितं पश्यति स एव यथार्थम् अवलोकयति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरम् न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। कुतो हि सः पुरुषः सर्वत्र समभावेन संस्थितं परमेश्वरं समानं नाम यथा अस्ति तथैव समानमेव समवलोकयन् आत्मना स्वं न नाशयति। कुतो हि यथासीत् तथैव स ददर्श। अतएव स परमगतिं प्राप्नोति। प्राप्तवतः पुरुषस्य लक्षणं समुच्यते।
प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। यः पुरुषः सर्वाणि कर्माणि सर्वप्रकारेण प्रकृत्या क्रियमाणं पश्यति, अर्थात् यावत् प्रकृतिः वर्तते तावत् कर्मणां भवनं पश्यति, तथा आत्मानम् अकर्तारूपेण निरीक्षते, स एव यथार्थम् अवलोकयति। यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तदा। यस्मिन् काले मनुष्यः भूतानां चित्रविचित्रभावेषु एकं परमात्मानं प्रवाहितं स्थितं च पश्यति, तथा तेन परमात्मना परिपूर्णं भूतानां विस्तारं च निरीक्षते, तस्मिन् समये स ब्रह्म प्राप्तिं करोति। यस्मिन् क्षणे आगतेयं स्थितिः तस्मिन्नेव क्षणे प्राप्नोति परमपदम्। इदं लक्षणं स्थितप्रज्ञमहापुरुषस्य अस्ति। अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। कौन्तेय, अनादित्वात् गुणातीतत्वात् अयम् अविनाशी परमात्मा शरीरस्थितोऽपि वस्तुतः न किञ्चित् करोति, न कर्मभिः लिप्तः भवति। कथम्? यथा सर्वगतं सौक्ष्म्याद् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। येन प्रकारेण सर्वत्र परिव्याप्तं नभः सूक्ष्मतया न क्वचिल्लिप्तः भवति, तेनैव प्रकारेण सर्वत्र देहे स्थितः सन्नपि आत्मा गुणातीतत्वात् देहस्य गुणैः लिप्तः न भवति। अग्रे वदति कृष्णः, यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। अर्जुन, येन प्रकारेण एक एव सूर्यः सकलं ब्रह्माण्डं प्रकाशयति, तथैव एकैवात्मा सम्पूर्णक्षेत्रं द्योतयति। अन्ते निर्णयं ददाति, क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। अनेन प्रकारेण क्षेत्रक्षेत्रज्ञयोः भेदं तथा विकारसहितप्रकृतेः मोचनस्य उपायं ये ज्ञानरूपैः नेत्रैः दृष्टिगतं कुर्वन्ति, ते महात्मजनाः परब्रह्म परमात्मनि प्रविशन्ति। अर्थात् क्षेत्रक्षेत्रज्ञयोः अवलोकनस्य नेत्रस्य नाम ज्ञानमस्ति। ज्ञानञ्च साक्षात्कारस्य पर्यायः अस्ति। निष्कर्षः,
गीतायाः प्रारम्भे धर्मक्षेत्रकुरुक्षेत्रयोः नाम तु प्रथमं गृहीतम्, किन्तु तत् क्षेत्रद्वयं वस्तुतः कुत्र वर्तते? तयोः क्षेत्रयोः मूलस्थानं वक्तुम् अवशिष्टमासीत्, यत् स्थानं शास्त्रकारः प्रस्तुताध्याये स्वयं सुस्पष्टं कृतवान्। कौन्तेय, इदं शरीरमेकं क्षेत्रमस्ति। य इदं तथ्यं जानाति स क्षेत्रज्ञः अस्ति। स अस्मिन् क्षेत्रे न निबद्धः, प्रत्युत निर्लेपोऽस्ति, अस्य सञ्चालकः अस्ति। अर्जुन, सम्पूर्णक्षेत्रेषु अहमपि क्षेत्रज्ञः अस्मि। अन्यैः महापुरुषैः साकं स्वयम् अतोलयत् सः। स्पष्टमस्ति यत् श्रीकृष्णः अपि समासीत् एकः योगी। यतोहि यो जानाति स क्षेत्रज्ञः इति महापुरुषाणाम् उक्तिः। अहमपि क्षेत्रज्ञोऽस्मि, अर्थात् परममहापुरुषतुल्योऽहमप्यस्मि। तेन यादृशं क्षेत्रमस्ति, यावद्विकारसंयुक्तोऽस्ति, क्षेत्रज्ञो यावान् प्रभाववान् अस्ति, तदुपरि प्रकाशं प्रस्तारितवान्। अहमेव कथयामि इति नैतत् पर्याप्तम्, महर्षिभिः अपि एतदेव कथितम्। वेदानां छन्दसु अपि तदेव विभज्य दर्शायितम्। ब्रह्मसूत्रेऽपि तदेव मिलति। शरीरं यत् क्षेत्रमस्ति, किं इयदेवास्ति यत् परिमितं दृश्यते? अस्योत्पत्तिं नु येषां महान् सहयोगः अस्ति तान् गणयन् वदति यदष्टधा मूलप्रकृतिः, अव्यक्तप्रकृतिः, दशेन्द्रियाणि, मनश्चैकम्, इन्द्रियाणां पञ्चविषयाः, आशा, तृष्णा, वासना च अनेन प्रकारेण एतेषाम् उक्तविकाराणां सामूहिकं मिश्रणम् इदं शरीरमस्ति। यावदिमे विकाराः स्थास्यन्ति तावत् शरीरमपि येनापि केन रूपेण स्थास्यति एव। एतदेव क्षेत्रमस्ति, यस्मिन् उक्तं सदसद्बीजं संस्काररूपेणाङ्कुरति। यः तथ्यमिदं जानाति स क्षेत्रज्ञः अस्ति। क्षेत्रज्ञस्य स्वरूपं वर्णयन् ईश्वरीयगुणधर्मेषु प्रकाशञ्च दत्तवान्। तेनोक्तञ्च क्षेत्रज्ञः क्षेत्रस्य प्रकाशकः अस्ति। तेनोक्तं साधनायाः पूर्तिकाले परमतत्त्वपरमात्मनः प्रत्यक्षीकरणमेव ज्ञानमस्ति। ज्ञानस्य अर्थः साक्षात्कारः, बोध्यः। एतदतिरिक्तं सर्वम् अज्ञानमस्ति। ज्ञातुं योग्यं वस्तु परात्परब्रह्मैवास्ति। तत् नासत् सच्च इति द्वाभ्यां परमस्ति। तज्ज्ञातुं जनाः हृदये ध्यायन्ति, बहिः प्रतिमां संस्थाप्य नहि। बहवः जनाः सांख्यमाध्यमेन ध्यायन्ति, तर्हि केचन शेषनिष्कामकर्मयोगस्य समर्पणेन सह तस्य प्राप्तेर्हेतोः उक्तः निर्धारितकर्मणः आराधनायाः आचरणं कुर्वन्ति। ये तद्विधिं न जानन्ति ते जनाः तत्त्वस्थितेभ्यः महापुरुषेभ्यः श्रुत्वा आचरणं कुर्वन्ति। तेऽपि परमकल्याणं प्राप्ताः भवन्ति। अतः न किञ्चित् परमात्मतत्त्वं बुद्धौ समागच्छेत् तदा तेन महापुरुषस्य सत्सङ्गः करणीयः। स्थितप्रज्ञमहापुरुषाणां लक्षणं वर्णयन् योगेश्वरः श्रीकृष्णः अगादीत् यत् यथाकाशं सर्वत्र समं वर्तमानं सदपि निर्लेपं वर्तते, यथा सूर्यः सर्वत्र प्रकाशं कुर्वन् अस्ति निर्लेपः।
तेनैव प्रकारेण स्थितप्रज्ञपुरुषः सर्वत्र समानभावेन स्थितम् ईश्वरं यथास्ति तथैव द्रष्टुं सामर्थ्यवान् पुरुषः क्षेत्रात् अथवा प्रकृतितः सर्वथा निर्लेपोऽस्ति। अन्ततस्तेन निर्णयो दत्तः यत् क्षेत्रक्षेत्रज्ञयोः ज्ञानरूपनेत्रैः ज्ञानं कर्तुं सम्भवः। ज्ञान यथा अतीतप्रसङ्गे वर्णितं तस्य परमात्मनः प्रत्यक्षदर्शनेन सह प्राप्तावबोधः अस्ति। शास्त्राणि बहु रटित्वा पुनरावृत्तिः नास्ति ज्ञानम्। प्रत्युत स्वाध्यायात् तथा महापुरुषसकाशात् तत्कर्म बुद्ध्वा तस्मिन् कर्मणि प्रवृत्तो भूत्वा मनसा सहितेन्द्रियनिरोधः तस्य निरोधस्य च अपि विलयकाले परमात्मनः दर्शनेन सह या अनुभूतिः भवति तस्य अनुभूतेः नाम ज्ञानमस्ति। क्रिया अनिवार्यास्ति। अस्मिन् अध्याये मुख्यतः क्षेत्रज्ञस्य विस्तरेण वर्णनम् अकारि। वस्तुतः क्षेत्रस्य स्वरूपं व्यापकम् अस्ति। शरीर इति कथनं तु सरलमस्ति, किन्तु शरीरस्य सम्बन्धः कियत्पर्यन्तमस्ति? तर्हि समस्तब्रह्माण्डं मूलप्रकृतेः विस्तारमस्ति। अनन्तान्तरिक्षं यावत् भवतः शरीरस्य विस्तारमस्ति। तैः अन्तरिक्षस्थभूतिभिः भवतः जीवनम् ऊर्जस्वितमस्ति। तैर्विना भवान् क्षणमपि न जीवितुं शक्नोति। इदं दृश्यमानं भूमण्डलं सकलं जगत् देशप्रदेशाः भवतः चेदं दृश्यमानं शरीरं तस्याः प्रकृतेः एकः अणुरपि नास्ति। अनेन प्रकारेण क्षेत्रस्य एव अस्मिन् अध्याये सविस्तरं वर्णनम् अस्ति। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम 13 इति श्रीमत्परमहंसपरमानन्दस्य शिष्य स्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये क्षेत्रक्षेत्रज्ञविभागयोगो नाम 13 हरिः ॐ तत्सत्।